विषयः शुक्लयजुर्वेद अध्ययनपरिचयः। प्रस्तोत घनपाठी श्री पी.एम. विजयराघवशास्त्री, चेन्नई। अत्र उपोद्घातः शुक्लयजुर्वेदीय काण्वशाखापरिचयश्च प्रथमतः क्रियते। अनन्तरं शुक्लयजुषः आदित्यसम्प्रदायत्वं, तस्य नाम्नः विवरणञ्च प्रतिपाद्यते। तदनु संहिताग्रन्थस्य इयत्तापरिचयः, तत्र विषयानुक्रमणि अन्ते ईशावास्योपनिषच्च विव्रियेते। अनन्तरं ब्राह्मणादिग्रन्थाः, तेषां विषयविभागः, तत्र बृहदारण्यकोपनिषत् प्रस्तूयते। तदनन्तरं याज्ञवल्क्यस्य वाजसनेयत्वं, तच्छब्दविवरणम्। अनन्तरम् एतच्छाखागतस्वरविचारः प्रस्तूयते। अनन्तरं प्रातिशाख्यादिग्रन्थाः, अनन्तरम् ईशावास्यमन्त्रार्थश्च, ईशावास्य उपनिषदः कस्यचन मन्त्रस्य अर्थः विव्रियते। अनन्तरं वाजसनेयशाखायां यागादिप्रतिपादनं, शतपथब्राह्मणे भाषिकस्वरः, तत्रस्य शान्तिपाठः इत्यादिविषयमधिकृत्य प्रस्तावः भवति। अन्ते शुक्लयजुर्वेदभाष्यादिग्रन्थविषये च परिचयः कार्यते।